గోవింద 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 గోవింద. శ్రీచక్రవాసిని శ్రీనివాస ప్రియ శ్రీ శుభలక్ష్మి జయ జయ లక్ష్మి శ్రీ పద్మావతి జయ విజయ లక్ష్మి శ్రీ పద్మావతి జయ వరలక్ష్మి శ్రీ పద్మావతి జయ మహాలక్ష్మి శ్రీ పద్మావతి అమరవందిత అమిత శుభప్రద ఆనందకారిణి ఆశ్రిత వత్సల జయ జయ లక్ష్మి శ్రీ పద్మావతి జయ విజయ లక్ష్మి శ్రీ పద్మావతి జయ వరలక్ష్మి శ్రీ పద్మావతి జయ మహాలక్ష్మి శ్రీ పద్మావతి.
जनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहिमा शुक्रेण देवदीद्यत् अग्ने क्रत्वा क्रतो गुम्रनु यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्या अन्देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वीस्तनुवो वीतपृष्ठाः तया मदन्तः सधमाद्येषु वयग्स्यामपतयोरयीणाम् वैश्वानरो रश्मिभिर्मा पुनातु वातः प्राणेन शिरोमयो भूः द्यावा पृथिवी पयसा पयोभिः ऋतावरी यज्ञिये मा पुनीताम् बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनता येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संभृतगं रसं सर्वगं सपूतमश्नाति स्वदितं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः संभृतगं रसं तस्मै सरस्वती दुहे क्षीरगं सर्पिर्मधूदकं पावमानी स्वस्त्ययनीः सुदुघाहि पयस्वतीः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतगं हितं पावमानीर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्त्ययनीः सुदुघाहि घृतश्च्युतः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतगं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रः सुनीति सहमा पुनातु सोमस्वस्त्या वरुणः समीच्य यमो राजा प्रमृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। सूरायाहं विश्वादिन्द्राः सभाक्षाताः वासु
तो जनिमाः नियोजा प्रतिभागन्नदीधिमः प्राति भागन्नाध ह्यो धीमः ओ वा हे एस्ते नूना सुतक्रतावो इन्द्रजंविदमो मादा तेन नूनार्म दायिमा उवाहं दे गावः ये गावः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो ऋत्वा अत्यदिष्टद्दशाङ्गुलं पुरुष ये वेदगुं सर्वं यद्भूतं यच्च भव्यम् उदामृतत्वस्वेशानः यदन्नेनातिरोहति एतावानस्य महिमा अतोच्यायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वदुदैत्पुरुषः पादोऽस्येहाववात्मनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्माद् विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाद्यम् ग्रीष्मयुग्मः शरद्धविः सप्तास्यासन्वरिधयः त्रिसप्तसमिधः कृताः देवा यज्ञं तन्वानाः अबद्धं पुरुषं पशुं तैयज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यादृशयश्च ये तस्माद्यज्ञाः सर्वहुतः सम्भृतं वृषधाज्यं पशुगुस्तागुश्चक्रे वायव्यान् आरण्याङ्ग्राम्याश्च ये तस्माद्यज्ञाः सर्वहुतः ऋचः सामानि जग्निरे छन्दागुंसि जग्निरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त ये केचोभयादतः गावो जग्निरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं व्यदधुः कथिता व्यकल्पयन् मुखं किमस्य कौ बाहु काभूरु दावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरुददस्य यद्वैश्यः पद्भ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च
प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्यौः समवर्तत पद्भ्याम् भूमिर्दिशश्रोत्रात् तदा लोकागुम्न कल्पयन् वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णन्तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रतिशश्च तस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकम् महिमानः स्वजन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भूतः पृथिव्यैरसार्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णन्तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीना पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचम् ब्राह्मम् जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे ह्रीश्च ते लक्ष्मीश्यपत्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्वम् इष्टम् मनिषाना अमुम् मनिषाना सर्वम् मनिषाना ॐ सहस्रशीर्षम् देवम् विश्वाक्षम् विश्वशम्भुवम् विश्वन्नारायणम् देवमक्षरम् परमम् प्रभुम् विश्वतः परमम् नित्यम् विश्वन्नारायणगुम् हरिम् विश्वमेवेदम् पुरुषस्तद्विश्वमुपजीवति पतिम् विश्वस्याग्नेश्वरगुम् शाश्वतगुम् शिवमच्युतम् नारायणम् महाज्ञेयम् विश्वात्मानम् परायणम् नारायण परम् ब्रह्म तत्मन्नारायणः परः नारायण परो ज्योतिरात्मा नारायणः परः यच्च किञ्चिज्जगद्यस्मिन् दृश्यते श्रूयतेऽपि वा अन्तर्भयश्च यत्सर्वम् यात्म्यनारायणस्थितः अनन्तमव्ययम् कविगुम् समुद्रेऽन्तम् विश्वशम्भुवम् पद्मकोशप्रतीकाशगम् हृदयम् चाप्यधोमुखम् अधो निष्ट्यादितस्यान्तु नाभ्यामुपरितिष्ठति हृदयम् तद्विजानीय विश्वस्यायतनम् महत् सन्ततगुम् शिलाभिस्तुलम् भक्त्याकोशसन्निभम् तस्यान्ते सुशिरगम् सूक्ष्मम् तस्मिन् सर्वम् प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतोमुखः श्रोत्रबुद्धिभयम् तिष्ठन्नाहारमजरः कविः
सन्तापयसः सन्देहमापादतलमस्तकम् तस्य मध्ये वह्निशिखा अनीयोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्युल्लेखे भभास्वर वीतारशोकवर्तन्ते वीताभास्यानुपमा तस्य शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिवः सेन्द्रः सोऽक्षरः परमश्वराट् हृदगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेकं विरूपाक्षं विश्वरूपाय वै नमः ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोर्नकं वीर्याणि प्रवोचन्यः पार्थिवानि विममे रजागुंसियो अस्कभायदुत्तरगं सदस्थं विचक्रमाणस्ते गोरुगायो विष्णोरराडमसि विष्णो पृष्ठमसि विष्णोस्यप्ने स्थो विष्णोस्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा तदस्य प्रियमभिपातो अस्या नरो यत्र देवयवो मदन्ति उरुक्रमस्य स हि बन्धुरित्था विष्णोः पदे परमे मध्व उत्सः प्रतद्विष्णुस्तवते वीर्याय मृगो न भीमः कुचरो गिरिष्टाः यस्योरुषु विक्रमणेषु अधिक्षियन्ति भुवनानि विश्वा परो मात्रया तनुवा वृधाना न ते महित्वमन्वश्नुवन्ति उभे ते विद्मरजसि पृथिव्या विष्णो देवत्वं परमस्य वित्से विचक्रमे पृथिवीमेष एताम् क्षेत्राय विष्णुर्नदुषेदशस्यन् ध्रुवासो अस्य कीरयोजनासः उरुक्षितिगं सुजनिमाचकार त्रिर्देवः पृथिवीमेष एताम् विचक्रमे शतर्चसं महित्वा प्रविष्णुरस्तु तपसस्तवीयान् त्वेषगृह्यस्य स्थविरस्य नाम अतो देवा अवन्तु नो यदो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधानि दधे पदम् समूढपस्य वागुं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यतयतो व्रतानि पश्वसे इन्द्रस्य युध्यः सखा तद्विष्णोः परमं पदगं सदा पश्यन्ति सूरयः दिवि वचक्षुरादतम् तद्विप्रासो विवन्यवो जागृवागुं समिन्धते विष्णोर्यः परमं पदम् हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजा चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम् अश्वपूर्वां रथमध्या हस्तिनादप्रमोदिनी श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषता कांसोऽस्मिता हिरण्यप्राकारामार्द्रां ज्वलन्ति तर्पयन्ति
पद्मे स्थितां पद्मवर्णां तामिहोवह्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुजन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतुमान् देवसखः क्रीकृश्च मनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं दधातु मे क्षुत्पिपासामलाञ्ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्नुदने गृहात् गन्धद्वारान् दुराधर्षा नित्यपुष्टाङ्करीषिणीम् ईश्वरीगं सर्वभूतानां तामिहोपह्वये श्रियम् मनसः काममाकुतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य महिश्रीश्रयता यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लीतपस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां यःकरणीं व्यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहं पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व श्रिये जातः श्रिय निरीयाय श्रियं वयो जनितृभ्यो दधाति श्रियं वसाना अमृतत्वमायं भवन्ति सद्या सामितामितद्रौ श्रिय एवैनं तच्छ्रियामा दधाति सन्ततमृचा वशत्कृत्यं सन्तत्यै सन्धीयते प्रजया पशुभिः य एवं वेद ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् भूमिर्भूम्ना द्यौवरिणान्तरिक्षं महित्वा उपस्थे देवेर्दिमन्नादमन्नाद्यायादधे आयङ्गौ पुष्णिरग्रमीदसनन्मातरं पुनः पितरं च प्रयन्सुवः त्रिगुंशद्धामविराजति वाक्पतङ्गाय शिश्रिये प्रत्यस्य वहद्युभिः अस्य प्राणादपानत्यन्तश्चरति रोचना व्यक्षन्महिषः सुवः यद्वा क्रुद्वः परोपमन्युना यदवर्त्या सुकल्पमग्ने तत्तव पुनस्त्वोद्दीपयामसि यत्
ते मन्युपरोक्तस्य पृथिवीमनुदध्वसे आदित्या विश्वे तद्देवा वसवश्च समाभरन् मेदिनी देवी वसुन्धरा स्यात् वसुधा देवी वासवी ब्रह्मवर्चसः पितॄणां श्रोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसोदरी सदने सत्यायने सीदात् समुद्रवती सावित्री हनो देवी मह्यगी महोधरणी महोर्व्यतिष्ठा शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रपत्नी व्यापिनी सुरसरिदिहा वायुमती जलशयनी श्रियन्धाराया सत्यन्धोपरिमेदिनी सोपरिधत्तङ्गाया विष्णुपत्नीं महीं देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभां धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् शृण्वन्ति श्रोणाममृतस्य गोपा पुण्यामस्य उपशृणोमि वाचम् महीं देवीं विष्णुपत्नीमजूर्या प्रतीचीमेनागुं हविषा यजामः त्रेधा विष्णुरुगायो विचक्रमे महीं दिवं पृथिवीमन्तरिक्षं तच्छ्रोणैति श्रवयिच्छमाना पुण्यग्श्लोकं यजमानाय कृण्वति गृह्णाहि घृतवती सवितराधिपत्यै पयस्वतीरन्तिराशा नो अस्तु ध्रुवादिशां विष्णुपत्न्यघोरास्येषाना सहसोऽयमनोता बृहस्पतिर्मातरि सोतवायुः सन्धुवाना वाता अभिनो गृणन्तु विष्टं वो दिवो धरुणः पृथिव्या अस्येषाना जगतो विष्णुपत्नी शन्नो मित्रस्यं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु नो मित्रशं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं ऋतमवादिशं सत्यमवादिशं तन्मामावीत् तद्वक्तारमावीत् आवीर्माम् आवीद्वक्तारम् ॐ शान्तिः शान्तिः सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः नमो वाचे याचोदिता
या चानुनिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमः ऋषिभ्यो मन्त्रकृभ्यो मन्त्रपदेभ्यो मामृषयो मन्त्रकृतो मन्त्रपदयः पराधुर्माहमृषी मन्त्रकृतो मन्त्रपदीं परादां वैश्वदेवीं वाचमुद्यासगं शिवामदस्ताञ्जुष्टां देवेभ्यः शर्मणेभ्यो शर्म पृथिवी शर्म विश्रमिदं जगत् शर्म चन्द्रस्य सूर्यस्य शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मा अहमिदमुपस्तरणमुपसृणमुपस्तरणं मे प्रजायै वसूनां भूयादुपस्तरणमहं प्रजायै वसूना भूयासं प्राणापानो मृत्योर्मापादं प्राणापानो मामाहाजिष्टं मधुमदिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुमदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यादगं शुश्रूषे न्यां मनुष्येभ्यः शर्मा देवा अवन्तु शोभायै पितरो नुमदन्तु ॐ शान्ति शान्ति शान्तिः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्ति गातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः शन्नो वातः पवतां मातरिश्वा शन्नस्तपतु सूर्यः अहानिशं भवन्तु नः शगं रात्रिः प्रतिधीयताम् शमुषा नो व्युच्छतु समादित्य उदेतु नः शिवा नश्यन्तमा भव सुमृढीका सरस्वती माते व्योमहन्द्रसि इडायैवास्मशिव सुमद्वा स्तुमन्तो भूयास्त्वमावास्तोच्छित्स्मह्यवा स्वभूयाद्योऽस्मा द्वेष्टियं च वयं धिष्मः प्रतिष्ठासि प्रतिष्ठावन्तो भूयास्ममा प्रतिष्ठायाश्चित्स्मह्य प्रतिष्ठः भूयात् योऽस्मा द्वेष्टियं च वयं धिष्मः आवातवाहि भेषजं विवातवाहि यद्रपः दगुंभि विश्वभेषजो देवानां दूत ईयसे द्वामिवौ वातौ वात आसिन्धोरापरावतः दक्षं मे अन्य आवातु परान्यो वातु यद्रवः यदतो वातते गृहे मृतस्य निदर्हितः ततो नो देहि जीवसे ततो नो देहि भेषजम् ततो नो मह आवह वात आवातु भेषजम् शम्भोर्मयो भूर्नो हृते प्रण आयोगं ऋतारिषत् इन्द्रस्य गृहोऽसि तन्त्वा प्रपद्ये सघुस्साश्वः सहयन् मे अस्ति तेन
भूः प्रपद्ये भुवः प्रपद्ये सुवः प्रपद्ये भूर्भुवः सुवः प्रपद्ये वायुं प्रपद्ये देवतां प्रपद्येष्मानमाखनं प्रपद्ये प्रजापते ब्रह्मकोशं ब्रह्म प्रपद्य ॐ प्रपद्ये अन्तरिक्षम् उर्वन्तरं बृहदग्नयः पर्वतश्चयय वातस्वस्त्या स्वस्तिमान्तया स्वस्त्या स्वस्तिमानसानि प्राणापानौ मृत्योर्मापादं प्राणापानौ मामाहासिष्टं मयि मेधा मयि प्रजा मयि अग्निस्तेजो दधातु मयि मेधा मयि प्रजा मयीन्द्र इन्द्रियं दधातु मयि मेधा मयि प्रजा मयि सूर्यो भ्राजो दधातु युभिरक्तुभिः परिपातमस्मानरिष्टेभिरश्विना सौभगेभिः तन्नो मित्रो वरुणो मामहन्त मदितिः सिन्धुः पृथिवी उत द्यौः कयानश्चित्र अभुवतोति सदा वृतः सखा कया शशिष्ठया वृता कस्वा सत्यो मदानां मगुंहिष्ठो मत्सदन्धसः दृढाचिदारुजेवसु अभीषु नः सखीनामविता चरितॄणां शतं भवास्यूतिभिः वयस्सु पर्णा उपसेदुरिन्द्रं प्रियमेधारुषयो नाधमानाः अपध्वान्तमोन्नुहि मूर्धिचक्षुर्मुमुध्यस्वान् निधयेव बद्धान् शन्नो देवीरभीष्टय आपो भवन्तु पीतये संयोरभिस्रवन्तु नः ईशानावार्याणां क्षयन्तीश्चर्षणीनाम् अपो याचामि भेषजम् सुमित्रा न आप ओषधयः सन्तु दुर्मित्रास्तस्मै भूयासुर्योऽस्मान् द्वेष्टियं च वयं विष्मः आपो हिष्ठामयो भुवस्तान ऊर्जे दधातनात् महेरनाय चक्षसे यो वः शिवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामभो यस्य क्षयाय जिन्वथ आपो जनयथा जनः पृथिवी शान्ता साग्निना शान्ता सा मे शान्ता सुजगुं शमयतु अन्तरिक्षगं शान्तं तद्वायुना शान्तं तन्मे शान्तगं सुजगं शमयतु द्यौः शान्ता सादित्येन शान्ता सा मे शान्ता सुजगं शमयतु पृथिवी शान्तिरन्तरिक्षगं शान्तिर्द्यौः शान्तिर्दिशः शान्तिरवान्तरदिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरावः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्तिरजा शान्तिरश्वः शान्तिः पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्तिः शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः
तयाहगुं शान्त्या सर्वशान्त्या मह्यं द्विपदे चतुष्पदे दशान्तिं करोमि शान्तिर्मे अस्तु शान्तिः ये श्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मोत्तिष्ठन्तमनुतिष्ठन्तमामागश्रीश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामाहासिषुः उदायुषा स्वायुषो दोषधीनागं रसेनोत्पर्जन्यस्य शुष्मेनोदस्थाममृतागम् अनु तच्चक्षुर्देवहितं पुरस्तात् शुक्रमुच्चरत् पश्येम शरदः शतं जीवेम शरदः शतं नन्दाम शरदः शतं मोदाम शरदः शतं भवाम शरदः शतगं शृणवाम शरदः शतं प्रब्रवाम शरदः शतमजीता स्याम शरदः शतं जोक्षसूर्यं दृशे य उदगान्महतोर्नवाद्विभ्राजमानः शरीरस्य मध्या क्षमावृषभ लोहिताक्षसूर्यो विपश्चिन्मनसा पुनातु ब्रह्मणश्चोदन्यसि ब्रह्मण आनीस्तो ब्रह्मण आवपनमसि धारितेयं पृथिवी ब्रह्मण महीधारितमेनेन महदन्तरिक्षं दिवन्दाधार पृथिवीगं सतेर्भां यदहं वेद तदहं धारयामि मामद्वेदोऽसि विस्रसत् मेधा मनीषेमा विशतागुं समीची भूतस्य भव्यस्यावरुग्धे सर्वमायुरयानि आभिर्गीर्भिर्यदतो नवो नमाप्यायय हरिवो वर्धमानः यदा स्तोतुभ्यो महिगो त्रारुजासि भूयिष्ठभाजो अथ ते स्यामा ब्रह्म प्रावादिष्वतन्नो माहाः श्रेयान् पश्यसोऽसानि स्वाहा तन्त्वा भग प्रविशानि स्वाहा समाभग प्रविश स्वाहा तस्मिन् सहस्रशाखे निभगाहं त्वयिमृजे स्वाहा यदा वः प्रवतायन्ति यथा मासा अहर्जरम् एवं मां ब्रह्मचारिणः धातरायन्तु सर्वतः स्वाहा प्रतिदेशोऽसि प्रमाभाहि प्रमापद्य स्वाहा।